मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हल्सन्धिप्रकरणे भवामः। अस्य हल्सन्धिप्रकरणस्य अस्माकं क्रमे षोडशः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे वयं तत्र विसर्जनीयस्य सः इत्यस्य सूत्रस्य अपवादसूत्रं भवति। तत्र वाशरि इति यद्यपि तत् सूत्रम् अग्रे पठिष्यते, परन्तु प्रसङ्गानुरोधेन तस्य अपवादत्वेन अत्र उपस्थितिं वयं दृष्टवन्तः। तेन विकल्पेन विसर्गः प्राप्तः भवति। संस्कर्ता इति अनुनासिकानुस्वारपक्षयोः सः विसर्गः न भवतु, तस्य नाम सः विकल्पः न भवतु, तस्य विसर्गस्य नित्यतयैव तत्र सत्वं भवतु। तदर्थं तत्र सम्पुङ्कानां सो वक्तव्यः इति वार्तिकम् आरब्धम्। ततश्च अस्माभिः सत्वविधानानन्तरम् अर्थात् सम्पुङ्कानां सो वक्तव्यः इति विधानानन्तरं संस्कर्ता इति अनुनासिकानुस्वारपक्षे पक्षयोः तत्र द्विसकारयुक्तं रूपम् एकसकारयुक्तं रूपं च दृष्टम्। ततः परं समोवालोपमेके इति तत्र भाष्यवचनं पुरस्कृत्य तत्र समः मस्य लोपः एकेषाम् आचार्याणां नाम अन्येषाम् आचार्याणां मते भवति इति अस्माभिः तत्र दृष्टम्। अतः तत्र समः मकारस्य सकाशात् लब्धः यः ऋत्वविसर्गसत्वादिकं कृत्वा सकारः, तस्य सकारस्य लोपः भवति। अतः तत्र एकसकारयुक्तं रूपम् अपि लभ्यते। तत्र उक्तं मूले एव लोपस्यापि रुप्रकरणस्थत्वात् अनुस्वारानुनासिकाभ्याम् एकसकारयुक्तं रूपद्वयम् इति। तर्हि तत्र द्विसकारयुक्तं रूपम् अनुनासिकपक्षे अनुस्वारपक्षे च लब्धम्। एकसकारयुक्तं रूपं तत्र अनुनासिकपक्षे अनुस्वारपक्षे च लब्धम्। एवञ्च आहत्य एतावता तत्र अस्माकं सविधे 4 रूपाणि लब्धानि वर्तन्ते यदि वयं पश्यामः। तदनन्तरं तत्र उक्तं तत्र अनचिच इति सकारस्य द्वित्वपक्षे त्रिसकारमपि रूपं भवति। नाम अनचिच प्रथमः यः सकारः वर्तते, नाम यस्यां स्थितौ द्वौ सकारौ स्तः किल, तत्र प्रथमः सकारः, अपि च यस्यां स्थितौ नाम अनुनासिकपक्षे अपि अनुस्वारपक्षे अपि तत्र प्रथमः यः सकारः तस्य अनचिच इत्यनेन द्वित्वं भवति। अतः त्रिसकारम् अपि रूपद्वयं लभ्यते। तर्हि एकं रूपम् अनुनासिकपक्षे वृद्धं भवति, वृद्धम् अर्थात् अधिकं लब्धं भवति। एकं च रूपं त्रिसकारयुक्तम् अनुस्वारपक्षे अपि लब्धं भवति। एवञ्च षड्रूपाणि एतावता अस्माकं सविधे लब्धानि वर्तन्ते। सम्यक्। अस्मिन्नेव विचारे तत्र व्याख्यायां द्वित्राः पूर्वपक्षाः दृष्टाः, तेषां सिद्धान्ताः नाम उत्तरपक्षत्वेन सिद्धान्तपरतया निरासः वा प्रत्युत्तरप्रदानं वा अस्माभिः कृतम्। ततश्च तत्र अस्माभिः काचित् विशिष्टा तत्र आपत्तिः वा अथवा कश्चन पक्षः पूर्वपक्षः अस्माभिः गतपाठस्य अन्ते आरब्धः, यत् द्विसकारयुक्तं रूपं यत्र वर्तते तत्र प्रथमस्य सकारस्य अनचि च इत्यनेन कथं वा द्वित्वं स्यात् इति। कुतः इति चेत्
सः सकारः अचः परः नास्ति खलु इति आक्षिप्यते। केन? पूर्वपक्षिणा। कुतः? यतः तस्मात् प्रथमसकारात् पूर्वं वयं तत्र अनुस्वारं पश्यामः। नाम अनुस्वारपक्षे एषा चर्चा। अनुनासिकपक्षे तु क्लेशः एव नास्ति। अनुनासिकपक्षे तु अनचिच इत्यनेन प्रथमसकारस्य द्वित्वं भविष्यत्येव। कुतः? यतः तस्मात् प्रथमसकारात् प्राक् अनुनासिकः वर्तते अच्। अनचिच इत्यस्य कृते यः कोऽपि वा अच् भवतु, तत्र अचोराभ्यां द्वे इत्यस्मात् अनुवर्तते खलु। अचः परस्य नाम कीदृशादपि अचः परस्य तत्र अनुनासिको वा निरनुनासिकः वा इति नोच्यते। अतः अनुनासिकपक्षे तु अनचिच इत्यस्य प्रवृत्त्यर्थं क्लेशः नास्ति, तेन द्वित्वं भवेदेव। परन्तु अनुस्वारपक्षे अस्ति समस्या। यतः अनुस्वारः तु अच् नास्ति खलु। अस्माभिः अच्सु तु अनुस्वारः न पठितः। एवं किल वर्णसमाम्नायेषु तत्र नाम प्रत्याहारसूत्रेषु एतावता अस्माभिः तत्र अनुस्वारस्य तत्र दर्शनमेव न कृतम्। आम्, अनुनासिकपक्षे अनुनासिकः तु अजेव भवति। यतः तत्र मुखनासिकावचनोनुनासिकः एवं खलु। यः स्वरः मुखेन अनुनासिकया च उच्चार्यते अथवा यद्व्यञ्जनं तस्य अनुनासिकत्वं भवति, अनुनासिकसंज्ञा भवति। अतः प्रकृते तु तत्र अनुनासिकपक्षे तु सकारोत्तरवर्ती यः अकारः वर्तते सः अनुनासिकः एव अस्ति। एवं खलु। तर्हि तत्र तु द्वित्वाय क्लेशः नास्ति। परन्तु प्रकृते अनुस्वारः यः अस्ति सः कश्चन अच् नास्ति, परन्तु अचः परः अस्ति। सः अस्माभिः तत्र पठितं संज्ञायां यत् अचः परौ अनुस्वारविसर्गौ एवम्। एतादृशी एव शङ्का तत्र विसर्गविषये अपि भवति। विसर्गः अच् वा हल् वा अथवा कीदृशः सः वर्णः, अथवा स्वतन्त्रः एव सः वर्णः वर्तते वा। नाम यः अच्सु अपि नान्तर्भवति, हल्सु अपि नान्तर्भवति। अस्माभिः तु एतावता वर्णानां प्रकारद्वयमेव श्रुतम्, अचः हलः अर्थात् स्वराः व्यञ्जनानि। तर्हि एते क्व अन्तर्भवन्ति इति। के? विसर्गः अस्ति यथा, अनुस्वारः अस्ति यथा, एतादृशाः अन्येपि सन्ति यथा जिह्वामूलीयम्, उपधमानीयम्। एतेषां क्व अन्तर्भावः कर्तव्यः। तर्हि प्रकृते द्वित्वसन्दर्भे नाम तत्र अनुस्वारात् परतः नाम अनुस्वारपक्षे अनुस्वारात् परतः प्रथमः सकारः वर्तते, सः अनुस्वारः अच् अस्ति वा हल् अस्ति वा अथवा द्वयमपि नास्ति वा इति जिज्ञासा जायते। अनचिच इत्यस्य तु प्रवृत्तिः तदा एव भवितुम् अर्हति यदि यर् अनुस्वारात् परतः स्यात्। एवं खलु। अतः प्रकृते क्षन्तव्यः अचः परतः स्यात्। प्रकृते तु अनुस्वारात् परतः अस्ति यर्। स च अनुस्वारः अच् नास्ति, अतः अस्य सकारस्य द्वित्वं न स्यात् इति पूर्वपक्षिणा शङ्क्यते। इतः परं नाम एतावान् विषयः, एतावान् पूर्वपक्षः अस्माभिः गतपाठे उपस्थापितः। एतत् पुनः सूक्ष्मतया स्मर्तव्यः, यतः अग्रिमः यः विषयः अस्ति उत्तरपक्षत्वेन यत् समाधानं वर्तते अथवा यः सिद्धान्तः ग्रन्थे उक्तः वर्तते सः यदि अवगन्तव्यः तर्हि तत्र समस्या का अस्ति, समस्या आदौ अवगन्तव्या भवति। यतः समस्या एव यदि न अवगता तर्हि तस्याः समाधानमेव न जायते। पूर्वपक्षः नाम काचित् समस्या भवति अथवा काचित् शङ्का अथवा काचित् विप्रतिपत्तिः भवति इति। समीचीनं भवतु। तर्हि तत्र इदानीम् अग्रे उपायः कथनीयः वर्तते। एवञ्च हल्सन्धिप्रकरणस्य अस्माकं क्रमे 17 पाठः अपि अत्र आरब्धः भवति इति।
गतपाठस्य अन्ते अस्माभिः तत्र व्याख्यायाः पङ्क्तिः इत्थं पठिता आसीत्। तत्र पूर्वपक्षः एव आसीत् तस्मिन्। ननु वर्णसमाम्नाये अनुस्वारस्य पाठाभावात् अनच्त्वात्, नाम अनुस्वारस्य अनच्त्वात् ततः परस्य सकारस्य कथम् अनुस्वारपक्षे द्वित्वम् इति इत्यतः आह तत्र उच्यते। नाम समाधानं तत्र आह, समाधानं तत्र कथयति इति। तर्हि तत्र किमाह अनुस्वारविसर्गेति मूले पश्यन्तु। अनुस्वारविसर्गजिह्वामूलीयोपद्मानीयानाम् उपद्मानीययमानां, तत्र यमवर्णाः अपि वर्तन्ते। अकारोपरि शर्षु च पाठस्य उपसङ्ख्यातत्वेन अनुस्वारस्यापि अच्त्वात् इति। आदौ पङ्क्तेः सरलार्थम् अहं कथयामि, अतः मां शृण्वन्तु, पश्चात् व्याख्यां द्रक्ष्यामः। पश्यन्तु कति परिगणिताः: अनुस्वारः, विसर्गः, जिह्वामूलीयः, उपद्मानीयः, ततश्च यमः। एते पञ्च विषयाः अत्र परिगणिताः। अनुस्वारश्च, विसर्गश्च, जिह्वामूलीयश्च, उपद्मानीयश्च, यमश्च। अनुस्वारविसर्गजिह्वामूलीयोपद्मानीययमाः तेषाम् अनुस्वारविसर्गजिह्वामूलीयोपद्मानीययमानाम् एवं रीत्या विग्रहः अत्र कर्तव्यः। इतरेतरयोगद्वन्द्वसमासः भवति अस्मिन् पदे। अकारोपरि, अकारोपरि नाम अकारः क्व, अर्थात् अयुण् इत्यत्र यः प्रथमः एव अ इति वर्णः अस्ति तस्योपरि, उपरि नाम तस्मात् अग्रे, तत्रैव एतेषां पञ्चानां पाठः कर्तव्यः। नाम एते तत्रैव सन्ति इत्यर्थः। अकारेण सह एव तत्रैव वर्तन्ते इत्यर्थः। कुतः तर्हि दृश्यन्ते कुतः न इति जिज्ञासा स्यात् भवताम्। इति चेत् सत्यम्, एते न दृश्यन्ते, एते अदृश्यरूपेण तत्रैव भवन्ति। परन्तु अर्थात् सा युक्तिः काचित्, शास्त्रीययुक्तिः। नाम एतेषां वर्णसामाम्नायेषु नाम प्रत्याहारसूत्रेषु क्व तत्र स्थितिः अवगन्तव्या इति चेत् ते अयुण् इत्यत्रापि अकारस्य उपरि, अर्थात् अकारस्य पृष्ठभागे अथवा उपरि इति शब्दस्य अग्रे इत्यपि अर्थः भवति, तत्रैव सन्ति। तत्र तेषां स्थानं, तत्र तेषां वर्णेषु नाम वर्णपरिगणनसमये तत्र तेषां स्थानं वर्तते इति अस्माभिः बुद्धौ एकः विषयः स्थापनीयः। अग्रे उच्यते शर्षु च, नाम षर्वर्णाः ये सन्ति, के श ष स, एते त्रयः वर्णाः षर्वर्णाः वर्तन्ते। तेषु शर्षु कथयति शर्षु च पाठस्य उपसङ्ख्यातत्वेन, नाम तत्र पाठः उपसङ्ख्यातः वर्तते। तर्हि स्थलद्वये उपसङ्ख्यातः नाम उक्तः वर्तते, कथितः वर्तते, अथवा तत्र प्रतिपादितः वर्तते पाठः। तर्हि एतेषां पञ्चानां क्व स्थानं वर्तते? एकं स्थानं तु वर्तते अयुण् इत्यत्र यः अकारः तत्सविधे एव। द्वितीयम् एतेषां स्थानं वर्तते शर् प्रत्याहारे ये वर्णाः सन्ति श ष स, तेषु मध्ये एव क्वचित् एते भवन्ति। तत्र शकारानन्तरं वा षकारानन्तरं वा सकारानन्तरं वा नाम कथञ्चित् शर् प्रत्याहारे एतेषाम् अन्तर्भावः शर् प्रत्याहारे अपि भवति। एवं खलु शर् प्रत्याहारे त्रयः एव वर्णाः, अतः तेषु त्रिषु अपि एते भवन्ति इत्यर्थः। सम्यक्। तर्हि तत्र
किमुच्यते उपसङ्ख्यातत्वेन नाम परिगणितत्वेन नाम तत्र एतेषां स्थानं निश्चीयते अनुस्वारस्यापि अच्त्वात् नाम अनुस्वारः अपि अचि अन्तर्भवति। समीचीनं। तर्हि भवन्तः अत्र शङ्कां कुर्युः, भोः तत्र अचि नाम अयुण् इत्यत्र अकारः अच् प्रत्याहारे अस्ति, तस्मात् उपरि अर्थात् तस्मात् अग्रे सविधे एव एते पञ्च अपि सन्ति, अतः भवान् कथयति एते अचः सन्ति। परन्तु अपरत्रैव भवान् कथयति शर्षु अपि एते सन्ति, नाम शर् प्रत्याहारे अपि एतेषाम् अन्तर्भावः भवति। तर्हि एते शरः अपि सन्ति इति अर्थः ज्ञायते खलु इत्येतत् सत्यं। तर्हि शरः अपि एते यदि सन्ति तर्हि एतेषां हल्त्वमपि अस्ति खलु। यथा शरवर्णाः तु हल् प्रत्याहारे अन्तर्भवन्ति, नाम तानि व्यञ्जनानि सन्ति। तर्हि शर्षु एतेषाम् अन्तर्भावः कृतः, तर्हि हल्त्वमपि एतेषां वर्तते, एवं खलु। इति चेत् हल्त्वं साक्षात् इति न वक्तव्यं, शर्त्वम् इति वक्तव्यं। नाम शर्यन्तर्भावाः एते भवन्ति। शर्यन्तर्भावः भवति चेत् तदेव शर् हलि अपि वर्तते, नाम शर् एकः व्यञ्जनधर्मः, अतः व्यञ्जनत्वमपि एतेषां लभ्यते खलु। तर्हि प्रकृते संस्कर्ता इत्यत्र अनुस्वारपक्षे अस्य अनुस्वारस्य नाम प्रथमस्य सकारस्य अनचिच इत्यनेन द्वित्वं यदि कर्तव्यं तर्हि अस्य अनुस्वारस्य अच्त्वं स्वीकर्तव्यं वा शर्त्वं स्वीकर्तव्यं वा इति जिज्ञासां भवन्तः कुर्युः। तर्हि तत्र अहं पृच्छामि, अस्माकं कृते अनचिच इत्यस्य सूत्रस्य कृते कस्मात् परतः यर् अपेक्षितः इति चेत् अचः परतः। तर्हि अत्र उदाहरणानुरोधेन अस्य अनुस्वारस्य अच्त्वम् अपेक्षितं वा शर्त्वम् अपेक्षितं वा इति चेत् भवन्तः कथयेयुः अच्त्वम् अपेक्षितं। तर्हि भवन्तः चिन्तयेयुः शर्त्वं किमर्थम् इति चेत् तस्य उत्तरं वर्तते, क्वचित् उदाहरणेषु लक्ष्याणां सिद्ध्यर्थं, लक्ष्याणि अर्थात् उदाहरणानि सिद्ध्यर्थम् एतेषां शरधर्मः अपि अपेक्षितः। तच्च लक्ष्यं दृष्ट्वा अस्माभिः निश्चीयते यत् अत्र अनुस्वारस्य अच्त्वम् अपेक्षितम् अथवा अनुस्वारस्य एव न, एतेषां पञ्चानामपि एतेषाम् अच्त्वमपेक्षितम्, अतः इदं लक्ष्यं सिद्धं भविष्यति। प्रकृते एतेषाम् अच्त्वं न शर्त्वम् अपेक्षितम्, अतः एतेषां लक्ष्याणाम् अथवा अस्य उदाहरणस्य सिद्धिः भविष्यति। आम्, शर्त्वम् आदाय कानि उदाहरणानि साध्यन्ते तानि गच्छता कालेन स्वयमेव पुरतः आगमिष्यन्ति। कदाचित् व्याख्याता अपि कथयेत्, परन्तु सद्यः तु अस्माकं सविधे तादृशं लक्ष्यम् उपस्थितं वर्तते यदस्माभिः त्रिसकारयुक्तमपि संस्कर्ता इति रूपं साधनीयं वर्तते। अतः तत्र च द्विसकारयुक्तस्थितौ प्रथमस्य सकारस्य यदि द्वित्वं कर्तव्यं तर्हि अनचिच इति सूत्रेण भाव्यं, तस्य प्रवृत्त्या यदि भाव्यं तर्हि अनुस्वारस्य अच्त्वम् अपेक्षितं। यतः अचः परः यरः द्वित्वम्, अचः परस्य यरः द्वित्वं भवति इति कथ्यते अनचिच इत्यनेन। समीचीनम्। अतः एतादृश नियमं पुरस्कृत्य वयम् इदानीम् अनुस्वारपक्षे अपि सकारस्य द्वित्वं कर्तुं शक्नुमः इति मया सरलतया अस्याः पङ्क्तेः समन्वयनं भवतां पुरतः कृतम्। इदानीं वयं व्याख्यां प्रविशामः। व्याख्यायां प्रवेशादपि पूर्वं तत्र एका जिज्ञासा जायते। का जिज्ञासा? किं भोः, अयं नियमः कुत्र उच्यते? किम् एतदर्थं क्व उच्यते? किम् एतदर्थं कश्चन
किमपि सूत्रमस्ति वा, किमपि ऋषिवचनम् अस्ति वा, कश्चन सिद्धान्तः अस्ति वा, शिक्षावचनम् अस्ति वा, अथवा भवान् स्वपक्षादेव वदन् अस्ति इति चेत् ऋषिवचनम् अस्ति, तद् अग्रे कथयति व्याख्याता। किं पश्यन्तु, एतच्च अनुस्वारविसर्गेति इति उक्त्वा तदनन्तरं कथयति एतच्च हयवरट् सूत्रे भाष्ये स्थितम् इति। नाम तत्र अय्युण ऋलुक् एयोङ् अय्यौच् हयवरट् आदौ महाभाष्ये तद् पस्पशान्निकं भवति, तदनन्तरम् अय्युण् इति सूत्रस्य व्याख्यानं भवति, ऋलुक् इति सूत्रस्य व्याख्यानं भवति, तदनन्तरम् एयोङ् अय्यौच् अनयोः द्वयोः अपि सूत्रयोः युगपत् व्याख्यानं भवति, तदनन्तरं हयवर्ट् इति सूत्रस्य व्याख्यानं क्रियते महाभाष्यकारेण। विस्तृतं व्याख्यानं वर्तते तत्र। एकं सूत्रं भवन्तः यदा द्रक्ष्यन्ति तत्र एवमपि विचाराः भवितुम् अर्हन्ति वा इति अस्माकं विस्मयः जायते। कियान् विचारः तत्र पाणिनीसूत्रेषु महाभाष्यकारेण कृतः वर्तते। अस्तु, सोऽपि कालः आगमिष्यति। भवन्तः एवमेव स्वाध्यायक्रमे अग्रेसराः सन्ति एव श्रोतारः। कौमुदीं समाप्य वयं तत्र महाभाष्यम् आदाय एतत् कार्यं करिष्यामः इति अस्माकं कश्चन सङ्कल्पः वर्तते। तत्रापि महाभाष्यस्य तु वयं मुद्रणं, ध्वनिमुद्रणं चित्रसहितं करिष्यामः, अर्थात् वीडियो रूपेण करिष्यामः। भवतु नाम। एवं तर्हि कथयति पश्यन्तु इति एतच्च हयवरटसूत्रे भाष्ये स्थितं। नाम अयं सिद्धान्तः कः? जिह्वामूलीयोपद्मानीय यमानाम् अयुण् इत्यत्र यः अकारः तत्सविधे अपि च शर् प्रत्याहारे वा अन्तर्भावः लक्ष्यानुरोधेन कर्तव्यः इति भगवता तत्र महर्षिणा पतञ्जलिना सूत्रकारस्य अभिप्रायम् अथवा सूत्रकारस्य व्यवहारम् अथवा सूत्रकारस्य आशयं वीक्ष्य अयं सिद्धान्तः प्रतिपादितः वर्तते। यद्यपि सूत्रकारेण साक्षात् अयं विषयः नोक्तः, तथापि तस्य अभिप्रायः अथवा तस्य इङ्गितम् अर्थात् हिन्दीभाषायाम् उच्यते इशारा, तस्य इङ्गितं दृष्ट्वा वा अस्माकं महर्षिणा पतञ्जलिना यः तृतीयः ऋषिविशेषः व्याकरणशास्त्रे प्रसिद्धः, तेन अयं सिद्धान्तः सरलीकृत्य अस्माकं कृते बोधितः, येन वयं निर्भ्रान्ताः स्याम। समीचीनम्। अग्रे कथयति इकारोपरीति। अस्तु, मूलपङ्क्तेः अस्माभिः सामान्येन समन्वयनं कृतं वर्तते, अर्थः ज्ञातः वर्तते। अनुस्वारपक्षे अपि त्रयः सकाराः लभ्यन्ते अनचि च इत्यस्य प्रवृत्त्या अनुस्वारस्य अच्त्वात् इति ज्ञातं वर्तते। परन्तु व्याख्याता किं कथयति, कीदृशाः तत्र सिद्धान्ताः तेन विचाराः तेन उच्यमानाः सन्ति, तत्रापि वयं बुद्धिं करिष्यामः। किं कथयति पश्यन्तु। इकारात् उपरि पाठे पयस्सु इत्यादौ इणः परस्य विहितम् आदेशप्रत्यययोः इति षत्वं स्यात् इति भावः। नाम तत्र शङ्क्यते पूर्वपक्षिणा, किं भोः, अकारे एव कः विशेषः अस्ति, अकारस्य उपरि एव एतान् स्थापयति भवान् इति कः विशेषः अस्ति, इकारस्य उपरि स्थापयतु अथवा उकारस्य उपरि स्थापयतु इति चेत् नैव भोः, तथा नास्ति। अकारस्य उपरि एव अत्र अथवा अकारस्य सविधे, अकारस्य अनन्तरमेव एतेषां पञ्चानां पाठः कर्तव्यः। यदि इकारस्य उपरि अर्थात् इकारानन्तरम् अथवा इकारस्य सविधे एव भवान् यदि एतेषां पञ्चानां पाठं करोति, तर्हि इकारधर्मः अपि एतेषु प्रविशति। एवं खलु? तेन किं भविष्यति पश्यतु। नाम अचि अपि सर्वेषामपि अचां धर्मः एतेषु न प्रविशेत्, परन्तु अकारः यः एकः प्रथमः अच् वर्तते तद्धर्मः एव एतेषां भवेत् इति कथयन् अस्ति। किं कथयति पश्यन्तु। इकारात् उपरि पाठे, नाम इकारानन्तरं यदि एतेषां पाठः क्रियेत, तर्हि पयस्सु इत्यादौ इणः परस्य, नाम इदानीं
इकारस्य उपरि यदि पाठः कृतः तर्हि अयं नाम एतेषु पञ्चसु केषु अनुस्वारविसर्ग इत्यादिषु विसर्गोऽपि अस्ति खलु, तर्हि सः विसर्गः इकारधर्ममपि प्राप्नुयात् खलु, इकारश्च इणप्रत्याहारे अपि भवति खलु। अतः पयस्सु इति एकः प्रयोगः, पयस् इति शब्दस्य सप्तमीविभक्तेः बहुवचनान्तः प्रयोगः। सम्यक्। तर्हि तत्र यः विसर्गः दृश्यमानः वर्तते सः विसर्गः अधुना इणि अपि अस्ति, अर्थात् इण् प्रत्याहारे अस्ति। कुतः? इकारानन्तरम् अथवा इकारोपरि अस्य पाठः क्रियते तर्हि इकारवत् स्यात् अयम् अपि, नाम इकारः यः अच् तद्वत् स्यात् अयं कः विसर्गः। तर्हि इण् प्रत्याहारे अस्य अन्तर्भावः स्यात्। तेन एकं सूत्रं वर्तते, इणः शः कथयति, इणः परस्य विहितं नैव, इणः शः इति न, आदेशप्रत्यययोः इति षत्वं स्यात् इति भावः। आदेशप्रत्ययोः इत्यनेन किम् उच्यते? इणकोः नाम इण् प्रत्याहारस्थात् वर्णात् कवर्गाच्च परतः प्रत्ययावयवस्य सकारस्य षत्वं भवति इति अस्माभिः शब्दाधिकारे पठिष्यते। समीचीनं। तर्हि तेन आदेशप्रत्ययोः इत्यनेन प्रकृते षत्वं क्रियेत, नाम इणः इति विसर्गम् इणं मत्वा सकारस्य अथवा इण्त्वेन दृष्ट्वा सकारस्य षत्वं स्यात्। तेन पयःसु इति अपेक्षितं रूपं न लप्स्यते, परन्तु पयःषु इति अनिष्टः प्रयोगः लप्स्यते, यश्च प्रयोगः अस्माकं नापेक्षितः। अतः एतादृशी अनिष्टता यथा न प्रसरेत् तदर्थम् अस्माभिः तत्र अकारोपरि एव एतेषां पञ्चानां पाठः कर्तव्यः, इकारोपरि तु एतेषां पाठो न कर्तव्यः, अथवा अन्येषां वर्णानाम् उपरि वा। सम्यक् इति एकः विचारः। अस्य इतोपि स्पष्टता भविष्यति यदा भवन्तः आदेशप्रत्यययोः इति सूत्रस्य अर्थं ज्ञास्यन्ति। अतः सद्यः श्रुतं यदि पूर्णतया नावगतं तर्हि आदेशप्रत्यययोः इति शब्दाधिकारसूत्रम् अन्विष्य तत्र पादटिप्पणीं लेखितुं शक्नुवन्ति। यत् मया संस्कर्ता इत्यत्र कृतः विचारः षत्वविषयकः षत्वापत्तिविषयकः यः विचारः कृतः तद्विषये पुनः द्रष्टव्यं वर्तते। परन्तु यदि भवतां प्राक्परिचयः आदेशप्रत्यययोः इत्यस्य वर्तते तर्हि तु क्लेशः एव नास्ति। समीचीनम्। अग्रे कथयति, कश्चित्तु इणः शः इति षत्वं स्यात् इति वदन् बभ्राम इति। क्व अत्र पयःसु इत्यत्र इणः शः इत्यनेन षत्वं स्यात् इति उक्त्वा बभ्राम नाम भ्रमं प्राप्तवान् सः। अत्र भोः इणः शः इत्यनेन षत्वं न, अत्र आदेशप्रत्यययोः इत्यनेन एव षत्वं वर्तते। कुतः इति चेत् कथयति, तत्र विसर्गस्य एव षत्वविधेः। इणः शः इति सूत्रन्तो विसर्गस्य षत्वं करोति। प्रकृते वयं विसर्गस्य षत्वं न कुर्वन्तः स्मः। प्रकृते तु वयं पयःसु इत्यत्र प्रकृते तु वयं विसर्गम् इणत्वेन मत्वा प्रत्ययस्थः यः सकारः, सुप् इति प्रत्ययस्थः यः सकारः तस्य षत्व अनिष्टापत्तिं चिन्तयन्तः स्मः, नाम अनपेक्षितं षत्वं चिन्तयन्तः स्मः। एवं खलु। अतः इणः शः इत्यनेन अत्र षत्वं स्यात्। अतः इण् प्रत्याहारे तत्र एतेषां पञ्चानाम् अनुस्वारादीनां पाठः न कर्तव्यः, अपि तु अकारस्य उपरि पाठः कर्तव्यः इति यः कथयति सः तु भ्रान्तः। सः भ्रमेण तथा अविचिन्त्य प्रमादात् चिन्तनम् अकृत्वैव तथा उक्तवान् इति। यतः इणः शः इति तु विसर्गस्य षत्वं करोति। प्रकृते विसर्गस्य षत्वस्य विषयः न चर्च्यते। प्रकृते तु विसर्गः इणत्वेन इण् प्रत्याहारे अन्तर्भवेत् कदाचित् यदि इकारस्य उपरि पाठः क्रियेत, तस्मात् सुपः सकारस्य षत्वं स्यात्। अतः तदेव उक्तवान्, तत्र विसर्गस्य एव षत्वविधेः। तत्र नाम क्व
अहं पुनः पुनः कुत्र इति वदन् गच्छामि, ततः क्व इति आयाति मुखात्। तत्र भवन्तः चिन्तयेयुः किमर्थम् एषः कुत्र इत्यस्य स्थाने क्व इति वदति इति चेत्, कुत्र इति प्रयोगः लौकिकः नास्ति, वैदिकः अस्ति। तद् ज्ञास्यते, अग्रे ज्ञास्यते। अतः एव भवन्तः अवधानं कुर्वन्तु। टीकायां क्वापि अथवा ग्रन्थे, मूलग्रन्थे वा क्वापि लौकिके व्यवहारे कुत्र इति प्रयोगः न क्रियते, परन्तु लोके सः रूढः जातः वर्तते, सः भिन्नः विषयः। परन्तु कुत्र इत्यस्मिन् एव अर्थे लोके अस्माभिः क्व इति प्रयोगः प्रयोक्तव्यः। अतः इतः परं भवन्तः अवधानं कुर्वन्तु। क्व इत्यस्य अर्थः कुत्र, तत्र अस्ति सिद्धान्तः, अग्रे प्रतिपादयिष्यते। भवतु नाम। तर्हि एतादृशं भ्रमं कश्चन प्राप्तवान्, सः तु प्रमादवशादेव नाम अथवा भ्रमवशादेव तथा उक्तवान्। वस्तुतः अत्र इणः शः इति न, पयस्सु इत्यत्र आदेशप्रत्यययोः इत्यनेन एव तत्र षत्वस्य प्राप्तिः भवति। इणः शः इति कः भ्रमं तथा प्राप्तवान्, तत्तु एषः न उक्तवान्। तदर्थं ग्रन्थान्तराणि द्रष्टव्यानि। कदाचित् प्राचीनस्यापि इदं खण्डनं भवितुम् अर्हति, परन्तु सद्यः तद्द्रष्टव्यम्। अथवा एतेन तथा कस्यचित् व्याख्यानं तथा श्रुतं वा पठितं स्यात् वा, तस्य भ्रमनिरासः अत्र क्रियमाणः वर्तते, तावदेव। सम्यक्, भवतु नाम। अग्रे कथयति, एवञ्च अनुनासिकपक्षे एकसकारं, द्विसकारं, त्रिसकारम् इति त्रीणि रूपाणि। एवं किल? एवम् अनुस्वारपक्षे अपि त्रीणि रूपाणि इति स्थितं। तर्हि आहत्य कति रूपाणि जातानि? एतावता 6 रूपाणि जातानि। कथं कथं जातानि तानि भवतां पुरतः पुस्तके टिप्पणीपुस्तिकायां लिखितानि वर्तन्ते। क्व कस्य सूत्रस्य प्रवृत्त्या सकारद्वयं लब्धं, क्षन्तव्यः, एकः सकारः लब्धः, सकारद्वयं लब्धं, त्रयश्च सकाराः लब्धाः। समीचीनम्। अतः एतावता अनुनासिकपक्षे त्रीणि रूपाणि, अनुस्वारपक्षे यानि त्रीणि रूपाणि, तेषां सम्यक्तया बुद्धौ स्थितिः स्थापनीया, यत् कथं कथम् एतानि रूपाणि लब्धानि वर्तन्ते इति। यतः अग्रिम इदानीम् अस्माभिः तदेव अष्टोत्तरशतं यावत् गन्तव्यं वर्तते। अष्टोत्तरशतं रूपाणि अत्र सिद्धानि भविष्यन्ति। अतः तत्र यदि एकापि शृङ्खला मध्ये अवगमनपथात् अवगमनपथे एकापि शृङ्खला मध्ये त्रुटिता यदि भविष्यति, तर्हि मध्ये सिद्धान्तस्य अवगमनाय कष्टं भवति, वयं भ्रान्ताः च भवामः। अतः एतावता 6 रूपाणि इमानि यानि साधितानि, तत्र अवधानं कर्तव्यं। सम्यक्। अग्रे किं कथयति तत्र पश्यामः। अनुनासिकवताम् इति। अग्रे आगच्छन्तु, मूले पङ्क्तिं पश्यन्तु। मूले उक्तम् अनुनासिकवतां त्रयाणां शरः खयः इति कद्वित्वे षट् इति। इदानीं भवद्भिः एकं कार्यं कर्तव्यम्। अनुनासिकपक्षे यानि त्रीणि रूपाणि सन्ति तानि एकत्र लिखितानि एव स्युः, अहं विश्वसिमि। अनुस्वारपक्षे यानि त्रीणि रूपाणि सन्ति तानि पृथक् भवद्भिः क्रमशः लिखितानि स्युः इति अहं भावयामि। भवतु। इदानीं पङ्क्तिं पश्यन्तु, मूलपङ्क्तिं पुनः पश्यन्तु। अनुनासिकवताम् अर्थात् अनुनासिकवन्तः ये वर्तन्ते, यानि त्रीणि रूपाणि एतावता लब्धानि वर्तन्ते, तेषां त्रयाणां रूपाणां शरः खयः इति कद्वित्वे षट्। एकं वार्तिकं वर्तते, शरः खयः। सम्यक्। तेन कद्वित्वे षट्, तेन तत्र अनुनासिके अनुनासिकपक्षे यानि रूपाणि वर्तन्ते तानि तत्र ककारस्य द्वित्वं क्रियते। तेन 6 रूपाणि नाम त्रीणि रूपाणि इतोपि वृद्धानि भवन्ति, अर्थात् अधिकानि लब्धानि भवन्ति। अतः आहत्य 6 रूपाणि भवन्ति इति। भवतु। एतावत्पर्यन्तमपि आगच्छामः। इदानीं व्याख्यां स्वीकुर्वन्तः अग्रे गच्छामः। किं कथयति पश्यन्तु। नाम अस्याः पङ्क्तेः समन्वयनाय किं कथयति, समन्वयनं कुर्वन् कथं वार्तिकम् उपस्थापयन् अस्ति इति व्याख्यातुः अपि वयं प्रकारं द्रक्ष्यामः। पश्यन्तु किमुच्यते। अनुनासिकपक्षे
एकद्वित्रिसकाराणाम् अर्थात् एकसकारयुक्तं द्विसकारयुक्तं त्रिसकारयुक्तं च यद्रूपं लब्धं वर्तते अस्माकं सविधे एतावता अपि च कस्मिन् पक्षे एषा चर्चा जायमाना अस्ति अनुनासिकपक्षे सम्यक् अनुस्वारपक्षे तु यानि त्रीणि रूपाणि सन्ति तेषां विषये तु चर्चा पश्चात् भविष्यति सम्यक् भवतु तर्हि तत्र अनुनासिकपक्षे एकद्वित्रिसकाराणां कद्वित्वे त्रीणि एवं खलु नाम ककारस्य द्वित्वे त्रीणि तदभावे त्रीणि इति षडित्यर्थः अर्थात् अनुनासिक नाम ककारस्य द्वित्वं वयं करिष्यामः तदा त्रीणि रूपाणि इतोपि वृद्धानि भविष्यन्ति ककारस्य द्वित्वाभावे तु त्रीणि रूपाणि आदौ सन्ति एव अतः आहत्य षड् रूपाणि भवन्ति इति अभिप्रायः उपरि किं कद्वित्वे षट् इति तर्हि तत्र कथयति अग्रे ननु ककारस्य अचः परत्वाभावात् कथम् अनचि च इति द्वित्वम् एवं खलु अनुनासिकपक्षे यानि रूपाणि वर्तन्ते तानि पश्यन्तु सम्यक्तया त्रीणि रूपाणि यानि भवतां पुरतः टिप्पणीपुस्तिकायां भवद्भिः लिखितानि सन्ति त्रिषु अपि रूपेषु यः ककारः अस्ति किं सः ककारः अचः परतः अस्ति इति चेत् नास्ति भवन्तः तत्र पश्यन्तः सन्ति सः ककारः तु सकारात् परतः अस्ति संस् सर्वत्रापि एकसकारयुक्ते रूपे वा द्विसकारयुक्ते रूपे वा त्रिसकारयुक्ते रूपे वा सकारात् परतः अस्ति सकारस्तु अच्न यदि तर्हि अनचि च इत्यनेन कथं वा अस्य ककारस्य द्वित्वं भवितुम् अर्हति एवं खलु यद्यपि एषः यर् प्रत्याहारे अन्तर्भूतः स्यात् नाम कः ककारः परन्तु अचः परः नास्ति अपि च अस्मात् परतः अच् न स्यात् नाम संस्कर्ता ततः परतः संस्कर्ता सत्यं ततः परः अच् अपि अस्ति एवं संस्कर्ता करता इति अस्ति ततः परतः अच् अपि अस्ति अनचि च तु किं कथयति अनचि नाम अच् परतः नापेक्षितः अतः कथञ्चिदपि नाम उभयथा अपि अनचि च इत्यस्य अत्र प्रवृत्तिरेव नास्ति ककारस्य द्वित्वविधानाय कुतः यरः परतः एषः ककारः नास्ति क्षन्तव्यः अचः परतः एषः ककारः नास्ति किञ्च अस्मात् ककारात् परतः अनच् नास्ति अच् अस्ति एवं किल अतः अनचि च इत्यनेन तु द्वित्वं न प्राप्नोति तर्हि कथम् अत्र द्वित्वं भवति इति तत्र कथयति अग्रे कथं द्वित्वम् इत्यत आह नाम तत्र द्वित्वस्य नियमम् अथवा विधानं सूचयति कः सः नियमः इति चेत् शरः खयः इति एवं खलु तत्र शरः इति पञ्चमी विभक्तेः एकवचनम् अस्ति खयः इति तत्र षष्ठी विभक्तेः एकवचनम् अस्ति सम्यक् कः अर्थः इति चेत् शरः परस्य खयो द्वे वा स्तः एवं खलु नाम शरप्रत्याहारे यः वर्णः तस्मात् वर्णात् परः यः खयवर्णः तस्य खयवर्णस्य द्वे वा नाम विकल्पेन द्वित्वं भवति इति वार्तिकार्थः नाम अयं वार्तिकस्य अर्थो भवति इति समीचीनं तर्हि पश्यामः एषः ककारः किं खै प्रत्याहारे अन्तर्भवति वा इति चेत् सत्यं खै प्रत्याहारे अन्तर्भवति अपि च अयं खयककारः किं शरः परतः वर्तते वा नाम शरप्रत्याहारात् परे वर्तते वा इति चेत् सत्यम् अस्मात् ककारात् पूर्वं कः वर्णः अस्ति त्रिषु अपि रूपेषु सकारः सः सकारः शरप्रत्याहारे अन्तर्भवत्येव स अतः एतेन द्वित्वं भविष्यति अतः कथयति व्याख्याता पश्यन्तु एवञ्च अनुनासिकपक्षे द्विककाराणि त्रीणि रूपाणि एकककाराणि त्रीणि इति षड्रूपाणि स्थितानि अतः भवन्तः इदानीं किं कुर्वन्तु यत्र अनुनासिकपक्षीयानि त्रिसकारयुक्तानि त्रीणि रूपाणि लिखितानि सन्ति खलु
तानि त्रीणि रूपाणि अधः पुनः लिखन्तु, तत्र ककारस्य द्वित्वं कुर्वन्तु। नाम अग्रे नाम यथा एतावता त्रीणि रूपाणि सन्ति तानि तथैव भविष्यन्ति, एकत्र परिवर्तनं। ककारः वारद्वयं लेखनीयः। यथा प्रथमं वदामि, कर्ता, एवं खलु। द्वितीयरूपे सकारद्वयं तु अस्ति एव द्वितीयरूपे, कर्ता। तृतीयरूपे कर्ता। एवं रीत्या भवन्तः एकस्मिन् पक्षे त्रीणि रूपाणि इतोपि अधिकानि लिखन्तु, तत्र ककारस्य द्वित्वं भविष्यति। एतत् कार्यं भवन्तः ध्वनिं स्थापयित्वा, अर्थात् ध्वनेः पौस् कृत्वा वा कुर्वन्तु, परन्तु अवश्यं कुर्वन्तु, स्पष्टता भविष्यति। समीचीनम्। एतत् कार्यं कृतं तर्हि पश्यन्तु, इदानीम् अस्माकं सविधे षड्रूपाणि अनुनासिकपक्षे एतावता लब्धानि वर्तन्ते। सम्यक्। एवमेव तत्र अनुस्वारपक्षे तु 12 रूपाणि इति भवति। पश्यन्तु किं कथयति व्याख्याता। नाम ककारस्य द्वित्वं कृत्वा यथा अत्र अस्माकं सविधे षड्रूपाणि लब्धानि, अनुस्वारपक्षे तु 6 न 12 रूपाणि लब्धानि भवन्ति। कथं? तत्रापि ककारस्य एव खलु द्वित्वं कर्तव्यं। कथं वा 12 रूपाणि तत्र लब्धानि भवन्ति इति चेत् तत्र युक्तिः अस्ति। का युक्तिः इत्यतः आह। अपि च एतावता इदानीम् अनुनासिकपक्षं किञ्चित् त्यजन्तु, अनुस्वारपक्षं प्रति आगच्छन्तु। भवतां टिप्पणीपुस्तिकायाम् अनुस्वारपक्षे इदानीम् उपरि त्रीणि रूपाणि वर्तन्ते एतावता। एकसकारयुक्तं रूपं, द्विसकारयुक्तं रूपं, त्रिसकारयुक्तं च रूपं। सम्यक्। तत्र इदानीम् आगच्छन्तु, तत्र कार्यं कर्तव्यमस्ति। अनुनासिकपक्षे 6 रूपाणि यानि सन्ति तानि तथैव भवन्तु सद्यः। तत्रापि कार्यं पश्चात् भविष्यति, परन्तु अनुस्वारपक्षे आगच्छन्तु। सम्यक्। तर्हि किं कथ्यते नाम इदानीं तानि यानि त्रीणि रूपाणि एतावता अनुस्वारपक्षे अस्माकं पुरतः वर्तन्ते, ततः तानि अपि सम्मेल्य कथं वा 12 रूपाणि भवन्ति इति अग्रे पश्यन्तु। विशेषः तदर्थं मूले कथयति। व्याख्यातं मूलं प्रति इङ्गितं करोति। किम्? अनुस्वारवताम् इति मूले पश्यन्तु। अनुस्वारवताम् अनुस्वारस्यापि द्वित्वे 12 इति। अस्य अर्थमादौ सरलतया अहं कथयामि। नाम अनुस्वारपक्षे यानि त्रीणि रूपाणि वर्तन्ते तत्र अनुस्वारस्यापि द्वित्वं भवति। केन भविष्यति? वक्ष्यते। अपि च कथयति अपि, अनुस्वारस्य अपि। तत्र अपिना किं ग्राह्यं? नाम अनुस्वारस्य अपि, नाम अनुस्वारस्य तु भवति, परन्तु तेन सह अन्यस्यापि कस्यचित् द्वित्वं भवति इति चेत् ककारस्य। सम्यक्। तर्हि त्रीणि रूपाणि यानि एतावता लब्धानि सन्ति खलु, तत्र यः अनुस्वारः अस्ति तस्य द्वित्वं भवति, अर्थात् अनुस्वारद्वयं लेखनीयम्। एवं खलु। सकारात् परतः यः अकारः, तस्मात् परतः एकः अनुस्वारः, तदनन्तरं पुनः अपरः अनुस्वारः। एवं रीत्या अनुस्वारस्य द्वित्वविधानेन कथं द्वित्वं भविष्यति अनुस्वारस्य तद् वक्ष्यते, परन्तु अवगच्छन्तु आदौ। नाम त्रिषु अपि रूपेषु सद्यः एतावता एकः अनुस्वारः दृश्यते। अधः त्रीणि रूपाणि कीदृशानि लप्स्यन्ते? यत्र अनुस्वारद्वयं भविष्यति। सम्यक्। अस्तु। तत्र अग्रे कथयति, व्याख्यातारम् अनुसरामः। ततः ककारस्यापि अत्र द्वित्वं कर्तव्यं वर्तते। तत्र व्याख्याता कथयति अनुस्वारस्य अपि इति अपिना ककारसङ्ग्रहः। नाम अपि यत्र वाक्ये यद् अपि इति प्रयुक्तं तेन ककारस्यापि द्वित्वं भवति इत्यर्थः। सम्यक्। तर्हि कथयति अनुस्वारपक्षे 1, 2, 3 सकाराणां रूपाणाम् अनुस्वारस्य शर्षु पाठस्य उपसङ्ख्यातत्वेन शर्त्वात् द्वित्वविकल्पे सति द्व्यनुस्वाराणि 3 ज्ञायते। एवं खलु। नाम तत्र द्वित्वं केन कर्तव्यं? शरः खयः इत्यनेन वा? नाम अत्र नाम अनुस्वारः यः अस्ति
सः शरि अपि अन्तर्भावः भवति खलु। पश्यन्तु, पङ्क्तिं पश्यन्तु। अनुस्वारपक्षे एकदद्वित्रिसकाराणां रूपाणाम् अनुस्वारस्य शर्षुपाठस्य उपसङ्ख्यातत्वेन, तत्र पूर्वमुक्तं खलु अनुस्वारविसर्गजिह्वामूलीय उपद्मानीय यमानां तत्र शर्षुपाठः वर्तते। अतः अयम् अनुस्वारः इदानीं शरि अपि अन्तर्भवति। शरि अन्तर्भवति तर्हि किमुच्यते? शर्त्वात्। तर्हि द्वित्वविकल्पे सति तर्हि शर्त् नाम एषः अनुस्वारः शर्सम्पन्नः, तर्हि द्वित्वस्य विकल्पः भवति। परन्तु द्वित्वं केन? शरः खयः इत्यनेन न। अनुस्वारस्य शरः खयः इत्यनेन द्वित्वं न। कुतः? यतः अयं तु शर् स्वयं वर्तते। शरः द्वित्वं भवति कदा? यदा सः शर् नैव क्षरः खयः इत्यनेन तु खयः द्वित्वं क्रियते। कदा? यदा सः खै शरः परतः भवति। अयञ्च यः अनुस्वारः वर्तते सः खै न, सः शर् वर्तते। एवं खलु? सः शर् वर्तते। अतः प्रकृते अत्र अनचिच इत्यनेन द्वित्वं भवति। कुतः? यतः शर् यः वर्तते, अनचिच इत्यस्य कृते किम् अपेक्षितम्? अचः परस्य यरोद्वेवा स्तः न तु अचि इति। तत्र अच् नाम अनुस्वारात् पूर्वम् अच् कः अस्ति? सकारोत्तरवर्ती अकारः। सम्यक्। सकारोत्तरवर्ती अकारः शर् वर्तते खलु, क्षन्तव्यः अच् वर्तते खलु। ततः परतः एषः अनुस्वारः, एषः यर् अस्ति। कथं? यतोहि शर् प्रत्याहारः यर् प्रत्याहारे अन्तर्भवत्येव, वा न वा? शर् प्रत्याहारस्य यर् प्रत्याहारे अपि अन्तर्भवत्येव। अतः शर्धर्मः यदि एतेषां वर्तते अनुस्वारादीनां, तर्हि एतेषां यर्धर्मः अपि अस्ति एव। अतः अचः परस्य अस्य यररूपस्य अनुस्वारस्य अनचिच इत्यनेन द्वित्वं भवति इति तदेव कथयन्नस्ति। शर्त्वात् द्वित्वविकल्पे सति द्व्यनुस्वाराणि त्रीणि रूपाणि। सम्यक्। एकानुस्वाराणि त्रीणि इति षट्। नाम भवतां पुरतः इदानीम् एक अनुस्वारयुक्तानि त्रीणि रूपाणि सन्ति खलु। अधः तानि पुनः लिखन्तु, परन्तु अनुस्वारद्वयं स्थापनीयं त्रिषु अपि रूपेषु। एकसकार द्विसकार त्रिसकारयुक्तेषु रूपेषु सर्वत्रापि अनुस्वारद्वयं लप्स्यते। केन? अनचिच इत्यनेन। कया युक्त्या? अनुस्वारस्य शर्त्वात्। शर्च यरि अन्तर्भवति। अतः अनचिच इत्यस्य सूत्रस्य प्रवृत्तिः भवति। अतः अनुस्वारस्य द्वित्वं भवति। तर्हि कानि रूपाणि लब्धानि एतावता? षड्रूपाणि। एकानुस्वारयुक्तानि त्रीणि, द्व्यनुस्वाराणि च त्रीणि, आहत्य षड्रूपाणि लब्धानि। तदेव व्याख्याता सर्वं बोधयन् अस्ति। इति षट्, एतावता षड्रूपाणि लब्धानि। सम्यक्। अग्रे कथयति। इदानीं यानि षड्रूपाणि अनुस्वारपक्षे एतावता लब्धानि वर्तन्ते, सम्यक्, तत्र इदानीं किं कर्तव्यं? षट्सु अपि रूपेषु किं? पश्यन्तु। अथ षण्णामपि येषां शरः खयः इति ककारस्य द्वित्वविकल्पे सति द्विककाराणि षट्, एकककाराणि षट्। सम्यक्। इदानीं भवन्तः किं कुर्वन्तु? एतावता अनुस्वार नाम एकानुस्वाररूपाणि त्रीणि रूपाणि सन्ति किल। द्व्यनुसाराणि नाम अनुस्वारद्वयं येषु त्रिषु रूपेषु वर्तन्ते, तानि कति जातानि? षट्। तानि इदानीं पुनः अधः लिखन्तु, परन्तु यदा भवन्तः अधः लिखन्ति तदा तत्र ककारस्य द्वित्वं कर्तव्यं। सम्यक्। तत्र ककारस्य द्वित्वं केन? शरः खयः, यथा अनुनासिकपक्षे द्वित्वं कृतमासीत् तद्वत् अत्रापि। एतदपि भवन्तः आडियो पौस् कृत्वा वा लिखन्तु, परन्तु अवश्यं लिखन्तु। तर्हि ककारस्य द्वित्वपक्षे अपि इदानीं षड्रूपाणि इतोपि वृद्धानि। तर्हि आहत्य कति जातानि? 12। तदेव कथयति। इति अनुस्वारपक्षे 12 नाम आहत्य 12 रूपाणि स्थितानि अनुस्वारपक्षे। सम्यक्। इदानीं कथयति। एवञ्च अनुनासिकपक्षे षट्। अनुनासिकपक्षे कति आसन्? षट् किल। अनुस्वारपक्षे 12 एवं किल। आहत्य कति जातानि? इति 18 रूपाणि
भवन्तः सर्वेषामपि यदि एतेषां रूपाणां परिगणनं कुर्युः तर्हि एतावता अनुनासिकपक्षीयाणि 6 अनुस्वारपक्षीयाणि च 12 रूपाणि आहत्य 18 रूपाणि भवन्ति इत्यर्थः। समीचीनम्। अग्रे कथयति येषामिति। मूले पश्यन्तु, मूले किमुक्तम्। येषाम् 18 अर्थात यानि रूपाणि एतावता 18 रूपाणि लब्धानि वर्तन्ते तेषां तकारस्य द्वित्वे, 18 अपि रूपेषु तकारः खलु दृश्यमानः वर्तते वा न वा? सर्वत्रापि संस्कर्ता त त इति तकारः दृश्यमानः वर्तते। तस्य द्वित्वे अग्रे कथयति मूले एव वचनान्तरेण पुनर्द्वित्वे एकतं द्वितं त्रितम् इति 54 इति। तद् कथं नाम 54 रूपाणि कथम् इत्येतत् पश्यन्तु, व्याख्यातारं प्रति आगच्छन्तु। 18तः इदानीं वयं 54 रूपाणि प्रति गच्छामः। किमुक्तं पश्यन्तु। उक्तानाम् 18 व्याख्यातारं पश्यन्तु। रूपाणां तकारस्य अचोरहाभ्यां 2 इति द्वित्वपक्षे सति, एवं खलु, प्रथमस्य तकारस्य नाम आदौ अचोरहाभ्यां 2 इत्यनेन द्वित्वविकल्पे सति, नाम द्वित्वविकल्पः नाम यस्मिन् पक्षे द्वित्वं भवति, केन? अचोरहाभ्यां 2 इति। अचोरहाभ्यां 2 इति सूत्रम् अस्माभिः पठितम् अस्ति। न ह्यस्ति, हर्यनुभवः इत्यादीनि रूपाणि साधितानि वर्तन्ते। तस्य अत्र प्रवृत्तिः अस्ति। अचः पराभ्यां रेफः वा हकाराभ्यां परस्य यरः 2 वा स्तः इति खलु उच्यते। अतः तेन किमुच्यते? द्वित्वविकल्पे सति, नाम द्वित्वस्य विकल्पः भवति। तर्हि सर्वत्र इदानीं द्वितकारयुक्तानि रूपाणि लभ्यन्ते इति, यदा द्वित्वं क्रियते इति, एवं खलु। तर्हि 18 आसन्, पुनः तकारस्य द्वित्वानन्तरं सर्वत्र तकारः वारद्वयं श्रोष्यते। कति रूपाणि जातानि? 36 रूपाणि, एवं खलु। तर्हि अग्रे कथयति प्रथमतकारस्य यणोमयो 2 वाच्ये इत्यपि पूर्वं वार्तिकं पठितमासीत्। कदा? शुद्ध्युपास्यः इति रूपसाधनवेलायाम्, एवं खलु। यणोमयो 2 वाच्ये इति पुनर्द्वित्वे, नाम तत्र यत्र तकारद्वयं लब्धं वर्तते तत्र पुनः तकारस्य द्वित्वं भविष्यति। केन? यणोमयो 2 वाच्ये इत्यस्य वार्तिकस्य प्रवृत्त्या। तर्हि 18 रूपाणि नाम स्वाभाव्येन 18 रूपाणि तु अस्माकं सविधे आसन्। तदा तेषु सर्वेषु एकतकारयुक्तं रूपं लभ्यते, एकतं रूपं लभ्यते। सम्यक्। अचोरहाभ्यां 2 इत्यनेन तस्य एव तकारस्य यदा द्वित्वं कृतं तदा पुनः इदानीं 18 रूपाणि अधिकानि जातानि। कति जातानि? 36। इदानीं यत्र द्वित्वं वर्तते, तकारस्य येषु रूपेषु द्वित्वं वर्तते तत्र पुनः यणोमयो 2 वाच्ये इति वार्तिकं यदि स्थापयामः तर्हि 3 तकाराः लभ्यन्ते। अर्थात् 18 रूपाणि इतोपि तादृशानि लभ्यन्ते यानि 3 तकारयुक्तानि भवन्ति। आहत्य कति जातानि? 54, एवं खलु। तर्हि तदेव कथयति यणोमयः इति पुनर्द्वित्वे एकैकस्य, एकतं द्वितं त्रितम्, एकैकस्य नाम 18 रूपाणि यानि आसन् तत्र विद्यमानस्य एकैकस्य, एकतं तु अस्ति एव, द्वितम् अर्थात् द्वितकारयुक्तं, त्रितम् अर्थात् त्रितकारयुक्तम् इति सङ्कलनया एकतानि 18 अर्थात् एकतकारयुक्तानि 18, द्वितान्यष्टादश अर्थात् द्वितकारयुक्तानि 18, त्रितान्यष्टादश अर्थात् त्रितकारयुक्तानि इतोपि 18 इति सङ्कलनया 450 रूपाणि, सङ्ख्ययापि लिखन् अस्ति स्पष्टतार्थं सर्वत्र व्याख्याता, 450 रूपाणि सम्पन्नानि इत्यर्थः। सम्यक्। तर्हि एतावता अस्माकं सविधे
चतुःपञ्चाशत् रूपाणि लब्धानि वर्तन्ते। सम्यक्। इदानीम् अष्टोत्तरशतं साधनीयानि वयं जानीमः, सरलः उपायः। एतावता यानि 54 रूपाणि लब्धानि वर्तन्ते, तेषां यदि द्विगुणितत्वम् अस्माकं पुरतः उपलब्धं स्यात् तर्हि अष्टोत्तरशतं रूपाणि भविष्यन्ति। परन्तु तानि कथं, किं तत्र विधानम् इति चेत् तद्विधानमपि अस्माभिः पठितम् अस्ति। अतः कथयति अग्रे। अनुनासिकत्वेति मूलं पश्यन्तु किमुक्तम्। आम्, अपि च मन्ये मूले इतः पूर्वं या पङ्क्तिः पठिता, येषाम् अष्टादशानां तकारस्य द्वित्वे वचनान्तरेण पुनर्द्वित्वे चैकतं द्वितं त्रितम् इति चतुष्पञ्चाशत् इति रूपाणि यानि सन्ति तानि लब्धानि, तानि सिद्धानि इति भवताम् एतावता विचारः स्पष्टः इति भावयामि। इदं चतुःपञ्चाशत्तः कथं वा अष्टोत्तरशतम् इति एतावन्ति रूपाणि भवन्ति, तत्र अग्रे कथयति किम्। अणोनुनासिकत्वेति, तत्र मूले पश्यन्तु, अणोनुनासिकत्वे अष्टोत्तरशतम् इति। एवं किल तर्हि तत्र उच्यते, सूत्रमस्माभिः पूर्वं पठितं किम्, अणो प्रगृह्यस्यानुनासिकः इति भवन्तः स्मरेयुः। एतत् सूत्रम् अस्माभिः अच्सन्धिप्रकरणे सर्वान्ते पठितम्। एवं खलु, तस्य अर्थं भवन्तः स्मरेयुः। कः अर्थः पठितः तत्र? अप्रगृह्यस्य अणः, नाम तादृशः अण् यः प्रगृह्यसंज्ञकः नास्ति, तत्रापि अण् परेण णकारेण वा पूर्वेण णकारेण वा इति अस्माभिः विचारः सूक्ष्मतया तत्र कृतः। तत्र अण् पूर्वेण एव णकारेण भवति, परेण तु एकत्र एव भवति। क्व अणुदितसवर्णस्य इत्यत्र। अतः अत्र नाम कः अर्थः तस्य? अप्रगृह्यस्य अणः अवसाने नाम अन्ते अनुनासिकः वा स्यात्, नाम अनुनासिकः विकल्पेन भवति इति। समीचीनं। तत्र दधिं दधि इति विकल्पेन रूपद्वयं लब्धं। तदेव सूत्रम् अत्र तस्य सूत्रस्यापि अत्र प्रवृत्तिः वर्तते, यतः तेनापि विकल्पेन कार्यं क्रियते। किं कथयति? अणो व्याख्यातारं पश्यन्तु। अणो प्रगृह्यस्यानुनासिकः इति तकारात् आकारस्य संस्कर्ता सर्वान्ते तकारानन्तरम् आकारः सर्वेषु अपि 54 रूपेषु वर्तते। तकारात् आकारस्य अनुनासिकत्वविकल्पे सति, अनुनासिकस्य विकल्पेन आनुनासिक्ये 54 खलु, नाम अनुनासिकपक्षे 54, तदभावे 54 तु सन्ति एव। नाम अस्माकं सविधे निरनुनासिकानि यानि नाम अन्ते विद्यमानस्य आकारस्य निरनुनासिकविषये उच्यते। अन्ते निरनुनासिक आकाररूपाणि यानि आकारयुक्तानि रूपाणि यानि 54 वर्तन्ते, तेषां सर्वेषामपि 54 आकाराणाम् अनुनासिकविधानेन इतोपि 54 रूपाणि लब्धानि भवन्ति। तदेव कथयति आनुनासिक्ये 54 तदभावे 54 इति सङ्कलनया अष्टाधिकं शतम् अर्थात् अष्टोत्तरं शतम् अथवा अष्टोत्तरशतं तत्र सङ्ख्यया अपि लिखति रूपाणि सम्पन्नानि इत्यर्थः। नाम एतावन्ति रूपाणि अत्र सम्पन्नानि भवन्ति। तर्हि एतेन अत्रत्यस्य विचारस्य अपि विशेषः सम्पन्नः भवति। तर्हि मित्राणि पश्यन्तु, अद्भुता युक्तिः अथवा अद्भुताः प्रयोगाः अस्माकं संस्कृतवाङ्मये विलसन्ति। एतादृशशब्दज्ञानेन अस्माकं अथवा शब्दपरिचयेन व्याकरणपरिचयेन अस्माकं व्याकरणपठनेन अस्माकम् अयं परिचयः जायते। कियान्
विशालवाङ्मयः कियत् विशालवाङ्मयम् अस्माकं संस्कृतवाङ्मयं वर्तते। एकस्य वर्णस्य रूपस्य अष्टोत्तरशतं भेदाः अत्र भवन्ति। अग्रे शब्दाधिकारे वयं क्वचित् 500 अपि अधिकानि रूपाणि एकस्य प्रयोगस्य पठिष्यामः। तादृशः अपि अग्रे एकः समयः शब्दाधिकारप्रकरणे आगमिष्यति। परन्तु इतः आरभ्य व्याख्याता मन्दं मन्दम् अस्माकं चिन्तनस्तरं बुद्धेः सामर्थ्यं च वर्धयन् अस्ति। अतः सर्वानपि विचारान् एतान् बुद्धौ संस्थाप्य वयं चिन्तनं यदि कुर्मः तर्हि सर्वापि स्पष्टता भवति इति तत्र अयम् एतावता संस्कर्ता इति एकस्य प्रयोगस्य यात्रया अस्माभिः अन्या अपि बहुविधा शास्त्रीया व्यवस्था अत्र ज्ञाता। पश्यन्तु अनुस्वारानुनासिकानां तत्र क्व तत्र नाम उपयोगः भवति इति तत्र नाम तेषां स्थितिः ते वर्णाः क्व पठ्यन्ते इति अस्माभिः ज्ञातं। वस्तुतः एतेषाम् अयोगवाहः इति नाम भवति। के नाम अयोगवाहाः इति नाम येषां ये योगं न वहन्ति, अर्थात् येषां योगस्य वहनं न भवति, नाम साक्षात् न दृश्यन्ते सूत्रेषु, ते अयोगवाहाः इति तत्र व्युत्पत्तिपूर्वकमपि अग्रे आगमिष्यति। अयोगवाहः इति एतेषां किमर्थं नाम वर्तते तदपि सर्वम् अग्रे चिन्तयिष्यते। अतः सद्यः एतेषां पञ्चानाम् अयोगवाहः न वर्तते योगः येषां साक्षात् प्रत्याहारसूत्रेषु अथवा सूत्रेषु, तादृशाः एते अयोगवाहाः भवन्ति। अतः तदपि वयम् अग्रे सर्वं विस्तरेण पठिष्यामः। सद्यः एतावता संस्कर्ता इति विचारसम्बद्धम् अस्माकं पुरतः या सरणि विचारसम्बद्धा प्रवृत्ता तं विचारं भवन्तः बुद्धौ स्थापयेयुः, चिन्तनं कुर्युः इति उक्त्वा अद्यतनपाठस्य अत्रैव उपसंहरणं करोमि। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हल्सन्धिप्रकरणस्यास्य तत्र अस्माकं क्रमे 17 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।